अथ द्वितीयोऽध्यायः। श्रीशुक उवाच प्रलम्बबकचाणूरतृणावर्तमहाशनैः मुष्टिकारिष्टद्विविधपूतनाकेशिधेनुकैः अन्यैश्चासुरभूपालैर्बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलीमागधसंश्रयः। ते पीडितानि विविशुः कुरु पञ्चालकेकयान् शाल्वान् विदर्भान् निषधान् विदेहान् कौशलानपि। एकेतमनुरुन्धानां ज्ञातः पर्युपासते हतेषु षट्सु बालेषु देवक्या औग्रसेनिना। सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्या हर्षशोकविवर्धनः। भगवानपि विश्वात्मा विदित्वा कंसजं भयं यदूनां निजनाथानां योगमायां समादिशत्। गच्छ देवी व्रजं भद्रे गोपगोभिरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले। अन्याश कंससंविघ्ना विवरेषु वसन्तिः देवक्या जठरे गर्भं शेषाख्यं धाम मामकम्। तत्सन्निकृष्य रोहिण्या उदरे सन्निवेशय अथाहमंशभागेन देवक्या पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्यां भविष्यसि। अर्चिष्यन्ति मनुष्यास्त्वां सर्वकामवरेश्वरीं धूपोपहारबलिभिः सर्वकामवरप्रदां नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि। दुर्गेति भद्रकालीति विरया वैष्णवीति च कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च माया नारायणीशानी शारदेदम्बिकेति च गर्भसङ्कर्षणा तं वै प्राहुसङ्कर्षणं भुवि। रामेति लोकरमणात् बलभद्रं बलोच्छ्रयात् सन्दिष्टैवं भगवता तथेत्योमिति तद्वचः। प्रतिगृह्य परिक्रम्य गां गता तत्तथाकरोत् गर्भे प्रणीते देवक्या रोहिणीं योगनिद्रया। अहो विस्रंसितो गर्भ इति पौरावचुक्रुषुः भगवानपि विश्वात्मा भक्तानामभयङ्करः। आविवेशांशभागेन मन आनकदुन्दुभेः स बिभ्रत्पौरुषं धाम भ्राजमानो यथा रविः। दुरासतोति दुर्धर्षो भूतानां सम्बभूवः ततो जगन्मङ्गलमच्युतांशं समाहितं शूरसुतेन देवी। दधार सर्वात्मकमात्मभूतं काष्ठा यथानन्दकरं मनस्तः। सा देवकी सर्वजगन्निवासभूता नितरां न रेजे भोजेन्द्रगेहेऽग्निशिखेवरुद्धा सरस्वती ज्ञानखले यथा सती। तां वीक्ष्य कंसः प्रभयाजितान्तरां विरोचयन्तीं भवनं शुचिस्मिताम् आहैष मे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्न पुरेयमीदृशी। किमद्य तस्मिन् करणीयमाशु मे यद् अर्थतन्त्रो न विहन्ति विक्रमम्। स्त्रिया स्वसुर्गुरुमत्या वधोऽयं यशश्रियं हन्त्यनुं कालमायुः। स एष जीवन् खलु सम्परेतो वर्तेत योऽत्यन्तनृशंसितेन देहे मृते तं मनुजा शपन्ति गन्ता तमोधं तनुमानिनो ध्रुवम्। इति घोरतमाद्भावात् सन्निवृत्तः स्वयं प्रभुः आस्ते प्रतीक्षन्स्तज्जन्म हरेर्वैरानुबन्धकृत्। आसीनः संविशन्स्तिष्ठन् भुञ्जानपर्यटन्महीं चिन्तयानो हृषीकेशम् अपश्यत्तन्मयं जगत्। ब्रह्मा भवश्च तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गीर्भिर्वृषणमैडयन्। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यमृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। एकायनोऽसौ द्विफलस्त्रिमूलः चतुरसः पञ्चविधषडात्मा सप्तक्त्वकष्टविटपो नवाक्षो
दशच्छदीद्विखगो ह्यादिवृक्षः त्वमेक एवास्य प्रसूतिः त्वं सन्निधानं त्वमनुग्रहश्च त्वन्माया संवृतचेतसस्त्वां पश्यन्ति नाना न विपश्चितो ये विपर्षि रूपाण्यवबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्वोपपन्नानि सुखावहानि सतामभद्राणि मुहुःखलानां त्वयम्बुजाक्षखिलसत्त्वधाम्नि समाधिनावेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाब्धिं स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवार्णवं भीममदभ्रसौहृदाः भवत्पदाम्भोरुह नामत्र ते निधाय याताः सदनुग्रहो भवान् येन्येरविन्दाक्षविमुक्तमानिनः त्वय्यस्तभावात् अविशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं पदं ततः पतन्त्यथो नादृतयुष्मदङ्ग्रयः तथा न ते माधवतापकाः क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानीकपमूर्धसु प्रभो सत्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेय उपायनं वपुः वेदक्रियायोगतपस्समाधिभिः तवार्हणं येन जनः समीहते सत्वं न चेद्धा तरिदं निजं भवेत् विज्ञानमज्ञानभितापमार्जनं गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्मकर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्याम् अनुमेयवर्त्मनो देवक्रियायां प्रतियन्त्यथापिः शृण्वन् गृह्णन् संस्मरयन्श्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेता न भवाय कल्पते दिष्ट्या हरेस्या भवतः पदो भुवो भारोपनीतस्तव जन्मनेशितुः दिष्ट्याङ्कितां त्वत्पदकैः सुशोभनैः द्रक्ष्यामगां द्यां च तवानुकम्पितां न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोधः स्थितिरप्यविद्यया कृता यतस्त्वय्य भयाश्रयात्मनि मत्स्याश्वकच्छप नृसिंहवराह हंस राजन्य विप्रविबुधेषु कृतावतारः त्वं पासिनस्त्रिभुवं च यथाधुनेश भारं भुवो हर यदुत्तमवन्दनन्ते दिष्ट्याम्बते कुक्षिगतः परपुमान् अंशेन साक्षात् भगवान् भवायनः मा भूद्भयं भोजपतेर्मुमूर्षोः गोप्ता यदूनां भविता तवात्मजः श्रीशुक उवाच इत्यभिष्टूय पुरुषं यद्रूपमनिदं यथा ब्रह्मेशानौ पुरोधाय देवा प्रतिययुर्दिवम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे द्वितीयोऽध्यायः।